हरिः ओं श्रीगुरुभ्यो नमः। देवस्य गृहे मुनयो वसन्ति देवानां कवयः पार्थिवासः। देव इदं मे सुमनश्यमानो धिवि देवो वसवो दीर्घमायुः। देवस्य गृहे गृहे देवस्य गृहे मुनयो मुनयो गृहे देवस्य गृहे मुनयः। गृहे मुनयो मुनयो गृहे गृहे मुनयो वसन्ति वसन्ति मुनयो गृहे गृहे मुनयो वसन्ते। मुनयो वसन्ति वसन्ति मुनयो मुनयो वसन्ति देवानां देवानां वसन्ति मुनयो मुनयो वसन्ति देवानां वसन्ति देवानां देवानां वसन्ति वसन्ति देवानां कवयः कवयो देवानां वसन्ति वसन्ति देवानां कवयः। देवानां कवयः कवयो देवानां देवानां कवयः पार्थिवास कवयो देवानां देवानां कवयः पार्थिवासः। कवयः पार्थिवास कवयः कवयः पार्थिवास इति पार्थिवासः। देवा इदं हिदं देवा देवा इदं हेम इदं देवा देवा इदं हेम इदं हिदं मे सुमनश्यमानो सुमनश्यमानो म इदं हे सुमनश्यमानो मे सुमनश्यमानो सुमनश्यमानो मे सुमनश्यमानो दिवि दिवि सुमनश्यमानो मे सुमनश्यमानो दिवि सुमनश्यमानो दिवि दिवि सुमनश्यमानो सुमनश्यमानो दिवि देवा देवा दिवि सुमनश्यमानो सुमनश्यमानो दिवि देवाः सुमनश्यमानः वितेषु मनश्यमानो दिवि देवा देवा दिवि दिवि देवा वसो वसो देवा दिवि दिवि देवा वसवः। देवा वसवो वसवो देवा देवा वसो दीर्घं दीर्घं वसवो देवा देवा वसो दीर्घं वसवो दीर्घं दीर्घं वसवो वसवो दीर्घमायुरायु दीर्घं वसवो वसवो दीर्घमायुः दीर्घमायुरायु दीर्घं दीर्घमायुः आयुर्यायुः।